ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। एतावत्पर्यन्तं गन्धवत्वं पृथिव्याः लक्षणमुक्तं। तत्र गन्धवत्वमित्येव कुतः उक्तं? रूपवत्वं रसवत्वम् अथवा स्पर्शवत्वम् इति किमर्थं नोक्तम् इति ज्ञातम्। इतः परम् अन्यदपि तत्र पुनः विशेषम् उक्त्वा किमर्थं गन्धवत्वमेव तत्र लक्षणमुक्तम् अन्यत् किमर्थं नोक्तम् इति उच्यते। अत्र पृथिव्यां द्रव्यत्वाख्यः गुणः घृतादौ दृश्यते, दृश्यन्ते इति नास्ति दृश्यते, तच्च द्रवत्वं नैमित्तिकम्। तत्र द्रवत्वम् अपि पृथिव्याम् अस्ति। कुत्र पृथिव्यां नाम इदानीं पाषाणे अथवा मृदि द्रवत्वं तु नास्ति, यतः तानि ते पदार्थाः घनपदार्थाः, घन इत्यस्य सालिड् इति अर्थः, अतः ते द्रवपदार्थाः न भवन्ति, अतः तत्र द्रवत्वं नैव ज्ञायते। किन्तु नास्ति च, किन्तु घृतं यदस्ति तत्र द्रवत्वम् अस्माभिः ज्ञायते। किन्तु तत्रापि द्रवत्वं कदा ज्ञायते? सर्वदा ज्ञायते वा? यथा जलम् उत्पत्तिप्रभृति जलं द्रवरूपमेव भवति। कदाचित् समयविशेषे कारणविशेषे च सति तत् घनरूपेण करकाकारेण दृश्यते, परिणमते। किन्तु द्रवत्वं तत्र स्वाभाविकमस्ति, सहजमस्ति, नेचुरल् इति उच्यते। किन्तु घृतं कीदृशम्? इदानीं घृतं कस्य द्रव्यस्य सम्बद्धना, कस्मिन् द्रव्ये अन्तर्भवति? पृथिव्यामेव अन्तर्भवति। घृतं पृथिव्यामेव अन्तर्भवति। किमर्थं? दुग्धस्य परिणामः अन्त्यतो गत्वा घृतरूपेण परिणामः भवति। दुग्धं कस्य परिणामः? गवादिभुक्त तृणादीनां परिणामः। तृणादयः कुत्र अन्तर्भवन्ति? पृथिव्यामेव अन्तर्भवन्ति। अतः घृतमपि पार्थिवमेव। किन्तु घृतम् आदौ उत्पद्यमानं तावत् घनरूपेण भवति। यदा तु तत्र अग्निसंयोगः, यदा ग्यास् स्टव् इत्यस्य उपरि अस्माभिः स्थाप्यते तदानीं तत्र द्रवरूपेण परिणमते। अथवा यदि बहिर्विद्यमानम् औष्ण्यं यदा अधिकं भवति, अतः शीतकाले घृतं कठिनं भवति, घर्मकाले तदेव घृतं पुनः द्रवरूपेण भवति। किमर्थं? तत्र अधिकम् औष्ण्यमस्ति परिसरे इत्यतः तत्र द्रवरूपं भवति। तर्हि तत्र द्रवत्वम् अस्ति इति ज्ञायते। किन्तु तद् द्रवत्वं कीदृशम् इत्युक्तौ तत् नैमित्तिकं द्रवत्वं। द्रवत्वं द्विविधं, सांसिद्धिकं नैमित्तिकम् इति द्विविधं। तत्र घृतादौ पृथिव्यां विद्यमानं द्रवत्वं नैमित्तिकं द्रवत्वं। नैमित्तिकम् इत्यस्य कः अर्थः? निमित्तजन्यं, नाम निमित्ते सति यद्भवति तत् नैमित्तिकं भवति। सांसिद्धिकं नाम नैसर्गिकम् अथवा नेचुरल्, सहजतया इति उच्यते खलु, तत् सांसिद्धिकं, संसिद्धतया भवति, संसिद्धं तथैव तत् सिद्धं भवति द्रव्यम्। इदानीम् अत्र नैमित्तिकं द्रवत्वम् अस्ति। तादृशमेव द्रवत्वं सुवर्णात्मके तेजसि च विद्यते। नैमित्तिकं द्रवत्वं कुत्र अस्ति? पृथिव्यां यथा वा विद्यते तद्वत् तेजसि अपि विद्यते। तेजसि कुत्र विद्यते? कुत्र स्फुटं ज्ञायते? सुवर्णादौ। सुवर्णादिकं तैजसं द्रव्यम्। आकर्जविषयः अस्ति सः। भौमदिव्यौदर्याकर्जभेदादिति भवति खलु, तत्र आकर्जः भवति, आकर्जं सुवर्णादि। तत्रापि द्रवत्वं तादृशमेव। कीदृशं? नैमित्तिकं। किमर्थं? तत्रापि यदा सुवर्णस्य अग्निसंयोगः भवति, यदा तत् अग्नौ संस्थाप्यते तदानीमेव तत्र द्रवत्वम् अस्माभिः सम्यक् ज्ञायते। अतः तत्र विद्यमानं द्रवत्वं कीदृशम् इत्युक्तौ तत् नैमित्तिकं भवति। तस्मात् नैमित्तिकद्रवत्वमपि लक्षणं न भवितुमर्हति। किमर्थं नैमित्तिकद्रवत्वं पृथिव्याः लक्षणं न भवति इत्युक्तौ, यथा पृथिव्यां नैमित्तिकं द्रवत्वमस्ति तद्वदेव तेजसि अपि नैमित्तिकद्रवत्वमस्ति। अतः पृथिव्याः इदं लक्षणं न भवितुमर्हति। अतः गन्धवत्वमेव पृथिव्याः लक्षणम्। इत्थञ्च पृथिव्यां रूपरसगन्धस्पर्श द्रवत्वरूपाः गुणाः सन्ति इति ज्ञातमस्माभिः। एवं सर्वेषु द्रव्येषु विद्यमानाः संख्या परिमाण पृथक्त्व संयोग विभागाख्याः पंचगुणाः सन्ति। कुत्र? पृथिव्यां।
संख्या परिमाण पृथक्त्व संयोग विभागाख्याः पंचगुणाः एवं गुरुत्वं परत्वापरत्वं चेति गुणाः पृथिव्यां भवन्ति। इदानीं पृथिव्यां के गुणाः सन्ति इति उच्यते। किं रूप रस गन्ध स्पर्श द्रवत्वाख्याः द्रवत्वानि एवं संख्या परिमाण पृथक्त्व संयोग विभागाः गुरुत्वं परत्वम् अपरत्वं च इति कृत्वा आहत्य त्रयोदश गुणाः पृथिव्यां विद्यन्ते इति ज्ञायते। किन्तु एतेषु सर्वेष्वपि विलक्षणः विशेषितः गुणः कः यत् पृथिव्यामेव विद्यते इत्युक्तौ गन्धः भवति सः। अतः गन्धः एव गन्धवत्वमेव पृथिव्याः लक्षणम् इत्युक्तम् इति। एतावता पृथिव्यां ये गुणाः सन्ति किमर्थञ्च गन्धवत्वमेव तत्र लक्षणम् इत्यपि ज्ञातम्। इदानीं पृथिव्याः विभागः क्रियते। कथं नित्या अनित्या च गन्धवती पृथिवी सा द्विविधा नित्या अनित्या च नित्यपृथिवी अनित्यपृथिवी चेति पृथिवी द्वेधा विभज्यते। पृथिवी आपः तेजः वायुः एतानि चत्वारि द्रव्याणि जन्यानि। जन्यानि इत्यस्य कः अर्थः? जन्यानि नाम उत्पत्तिशीलानि, उत्पद्यन्ते, तेषाम् उत्पत्तिर्भवति इत्यर्थः। अतः तानि द्रव्याणि जन्यानि इत्युच्यन्ते। स्वस्वपरमाणुभिः पृथिव्यादीनि आरभ्यन्ते। केभ्यः जायन्ते इत्युक्तौ परमाणुभ्यः जायन्ते इत्यर्थः। नैयायिकाः परमाणुवारम्भवादिनः। नैयायिकाः परमाणुवारम्भवादिनः इत्यस्य कः आशयः इत्युक्तौ यद्यदपि यत् स्थूलं जगत् दृश्यते तत्सर्वमपि परमाणुभ्यः जातम् इति न्यायवैशेषिक सिद्धान्तः। अतः तत्र परमाणवः मूलद्रव्याणि इत्युच्यन्ते। पृथिव्यादीनि चत्वारि द्रव्याणि प्रलये परमाणुपर्यन्तं नश्यन्ति। प्रलयः नाम कः? यदा सर्वस्यापि जगतः नाशः भवति तदा प्रलयः इत्युच्यते। सोऽपि प्रलयः द्विविधः इति तत्र तत्र ज्ञायते। तत्र अवान्तरप्रलयः इति महाप्रलयः इति च तत्र तस्यापि भेदः विद्यते। अन्त्यतो गत्वा लोकस्य यदा नाशः भवति कियत्पर्यन्तं नाशः भवति इत्युक्तौ परमाणुपर्यन्तं नाशः भवति। परमाणोः नाशः पुनः न भवति। अतः नाशः न भवति यस्य, अथवा एवमेव यस्य नाशः न भवति यस्य च उत्पत्तिर्नास्ति, यस्य च उत्पत्तिर्नास्ति तत् नित्यम् इत्युच्यते। यत् न उत्पद्यते नापि नश्यति तत् नित्यं भवति। तथा च परमाणवः अपि नित्याः, नाम तेषाम् उत्पत्तिरपि नास्ति, तेषां नाशोऽपि न भविष्यति इत्यर्थः। सृष्टिकाले द्वौ परमाणु संयुज्येते, नाम द्वयोः परमाणुवोः संयोगः भवति। कदा? सृष्टि आदौ, यदा सर्वमपि जगत् परमाणुरूपमस्ति, नाम परमाणवः एव सन्ति, जगत् स्थूलं जगत् किमपि नास्ति, तदा द्वयोः परमाणुवोः संयोगः भवति। तेन संयोगेन परमाणुद्वयसंयोगात् द्व्यणुकम् इति किञ्चित् द्रव्यम् उत्पद्यते। तदेव प्रथमम् आदिमं जन्यं जन्यं द्रव्यम् इति वक्तुं शक्यते। ततः स्थूला पृथिवी। इदानीं किं जातं? परमाणुद्वयस्य संयोगवशात् एकं द्व्यणुकम् उत्पद्यते। त्रयाणां द्व्यणुकानां संयोगवशात् एकं त्र्यणुकम् उत्पद्यते इत्युच्यते। त्र्यणुकप्रभृति यत् जगदस्ति, त्र्यणुकेभ्यः चतुर्णुकं, चतुर्णुकेभ्यः पञ्चाणुकम् इत्येवं रूपेण स्थूलं नाम किम्? अस्माभिः दृश्यमानं सर्वमपि द्रव्यजातं एवमेव रीत्या उत्पद्यते इत्याशयः। तथा च ततः स्थूला पृथिवी आरभ्यते। ततः नाम किं? द्व्यणुकादारभ्य, स्थूला नाम दृश्यमानं, घटः पटः अथवा कुड्यं यत्किञ्चित् भवतु पार्थिवं, तत्सर्वमपि स्थूलं यदस्माभिः दृश्यते तत् स्थूलं, तत्सर्वम् एवमेव रीत्या उत्पद्यते। पार्थिवाः सर्वे पदार्थाः
एवमेव उत्पद्यन्ते। ततश्च द्व्यणुकमारभ्य सर्वे पार्थिवाः पदार्थाः अनित्याः। अनित्याः नाम तेषां नाशः भवति। किमर्थं? ते उत्पन्नाः, येषाम् उत्पत्तिरस्ति तस्य प्रायः नाशः भवति। अतः तेषाम् अनित्यत्वम् इति अयं स्वभावः, अयं गुणः। नाम तेषां गुणः नाम अयं स्वभावः इति वक्तव्यम्। एते कार्यरूपाः। तथा च किं जातं? तत्र गन्धवती पृथिवी सा द्विविधा, नित्या अनित्या च, नित्या परमाणुरूपा, अनित्या कार्यरूपा। कार्यरूपा इत्यस्य एवमेव अर्थः। द्व्यणुकप्रभृति सर्वापि पृथिवी कार्यरूपा, परमाणुरूपा पृथिवी नित्या, कार्यरूपा सर्वा पृथिवी अनित्या, परमाणु मात्रं नित्यं। तस्मात् नित्या अनित्या इति पृथिवी द्विविधा भवति। अवगतं वा? सन्देहः अस्ति वा? पृथिवी पुनः त्रेधा विभज्यते। पुनः त्रेधा नाम किं? नित्यपृथिव्याः इति अनित्यपृथिव्याः इति न, पुनः सर्वस्याः अपि पृथिव्याः त्रेधा विभागः क्रियते। च पुनस्त्रिविधा शरीरेन्द्रियविषयभेदात् इति। शरीरम् इन्द्रियं विषयः इति त्रिविधः। पुनः त्रिविधा पृथिवी। पृथिव्यादिभिः चतुर्भिरपि भूतपदार्थैः शरीरम् आरभ्यते। पृथिवीलोकवासिनाम् अस्माकं शरीरं पार्थिवशरीरं भवति। इदानीं पृथिव्यप्तेजो वायूनाम् इति पृथिव्यादिभिः चतुर्भिः इत्युक्तौ पृथिव्यप्तेजो वायुभिः पदार्थैः भूतपदार्थैः शरीरम् आरभ्यते। नाम तत्तत् द्रव्यसम्बद्धं द्रव्य आरब्धं शरीरं। पृथिवी द्रव्यारब्धं शरीरं पार्थिवं, जलेन आरब्धं शरीरं जलीयम्, एवमेव तेजसा आरब्धं शरीरं तैजसम्, एवं वायवीयम् इत्यपि उच्यते। यद्यपि अस्मदादीनां शरीरं पाञ्चभौतिकमिति व्यपदिश्यते, एवमस्ति खलु। इदं शरीरं पाञ्चभौतिकम् इति। पाञ्चभौतिकं नाम पञ्चभूतेभ्यः जातम् इति पाञ्चभौतिकम् इत्युच्यते। तर्हि पञ्चभूतैः खलु जायते, कथमत्र उच्यते इदं पार्थिवमेव इति चेत् पञ्चभिरपि भूतैः इदम् उत्पन्नं, तथापि इदं पार्थिवमित्येव गीयते। नाम तथैव तस्य पार्थिवमित्येव तस्य व्यवहारः भवति, न तु जलीयमिति नापि तैजसमिति। किमर्थम्? अस्य यतः अस्य शरीरस्य उपादानकारणं पृथिवी। नाम मुख्यं कारणं किम् इति चेत् पृथिवी एव। तत्र यद्यपि अन्येपि पदार्थाः अन्यान्यपि द्रव्याणि विद्यन्ते अस्य उत्पत्तौ, कारणानि भवन्ति यद्यपि, तथापि मुख्यं तु तत्र कारणं पृथिवी एव भवति। जलादीनि चत्वारि भूतानि निमित्तकारणानि, तानि तत्र सहकारिकारणतया एव तिष्ठन्ति। तेषां तत्र मुख्यं कारणत्वं नास्ति। अतः अस्मच्छरीरं पार्थिवम् इति उच्यते। एवं शरीर इन्द्रियः। नैयायिकाः चक्षुरादीनि ज्ञानसाधनानि बाह्येन्द्रियाणि भौतिकानि मन्यन्ते। नाम नैयायिकैः इदानीं पञ्चज्ञानेन्द्रियाणि इति प्रसिद्धम्। इमानि पञ्चज्ञान कानि तानि? चक्षुः, नासिका नाम घ्राणं, जिह्वा, एवं त्वक्, श्रोत्रम् इति पञ्च ज्ञानेन्द्रियाणि इमानि। एवं मनः इत्यपि अतिरिक्तमपि स्वीक्रियते। तथा च एतेषु षट्सु पञ्च इन्द्रियाणि बाह्येन्द्रियाणि भवन्ति। नाम मनः अतिरिच्य यानि इन्द्रियाणि विद्यन्ते तानि बाह्येन्द्रियाणि इति कथ्यन्ते। नाम बहिर्विद्यमानानां, नाम शरीरात् बहिर्विद्यमानानाम् अथवा आत्मापेक्षया बहिर्विद्यमानानाम् अन्येषां विषयाणां ग्रहणाय उपयुज्यन्ते। नाम तानि साधनानि भवन्ति इत्यतः इमानि बाह्यानि इन्द्रियाणि इति कथ्यन्ते। तेषां भौतिकत्वम् अङ्गीक्रियते। भौतिकत्वं नाम भूतकारणकत्वं, नाम भूतेभ्यः जायमानत्वं। तथा च एतेषां भूतेष्वेव अन्तर्भावः, पञ्चभूतेषु अन्तर्भावः। नाम इदानीं यथा किं पार्थिवम् इन्द्रियं किं? घ्राणेन्द्रियं। घ्राणेन्द्रियं पार्थिवम् इत्युच्यते। तथा किं? पृथिवी द्रव्येण उत्पन्नं इन्द्रियं
घ्राणेन्द्रियम् इत्यर्थः। पंचभूतात्मकत्वात् एकैकानि इन्द्रियाणि एकैकेषु पृथिव्यादिषु अन्तर्भवन्ति इति तेषाम् अभिप्रायः। अयमेव उक्तम्। तन्मतानुसारेण घ्राणेन्द्रियं पार्थिवम्। किमर्थं पार्थिवम् इति चेत् यतः पृथिव्याः गुणः गन्धः घ्राणग्राह्यः, नाम पृथिव्यामेव विद्यमानः इति पूर्वं ज्ञातं खलु। तर्हि घ्राणेन्द्रियेण किं गृह्यते? रूपं गृह्यते वा, रसः गृह्यते वा न इत्युक्तौ गन्धः एव गृह्यते। अतः गन्धः कस्य गुणः? पृथिव्याः गुणः। अतः इदं भवति तत्र घ्राणेन्द्रियं पार्थिवम्। अतः घ्राणेन्द्रियं पृथिव्याम् अन्तर्भवति। एवं एतावत्पर्यन्तम् इन्द्रियस्यापि निरूपणं जातम्। अनन्तरं किमस्ति? शरीर इन्द्रिय विषयभेदात्। महोदय स्क्रीन् न दृश्यते। एवं वा? स्क्रीन् न दृश्यते। आं महोदय। पुनः एकनिमिषम्। इदानीं दृश्यते वा? न महोदय। भवतु, मम शब्दः श्रूयते खलु? आं महोदय, श्रूयते। आमाम्। कश्चन क्लेशः अस्ति इति मन्ये। महोदय अहम् इदं पठित्वा इदानीं न महोदय, न दृश्यते। न दृश्यते महोदय, रवीना चौधरी अस्ति खलु, सा दृश्यते वा? स्क्रीन् शेर् इति कारणात् न दृश्यते। भवतु, किञ्चिदेव अस्ति। अहं पुस्तकं दृष्ट्वा पठित्वा एव वक्ष्यामि। आम्। तत्र तृतीयः कः अस्ति? शरीर इन्द्रिय विषयभेदात्। इदानीं विषयः, विषयः नाम कः इत्युक्तौ भोगसाधनं विषयः। भोगसाधनं, भोगः नाम कः? भोगो नाम सुख दुःख अनुभवः। नाम यत् सुखम् अथवा दुःखम् अस्माभिरनुभूयते तत् भोगशब्देन व्यपदिश्यते शास्त्रे। तथा च एतादृशस्य सुख दुःख अनुभवस्य साधनं यद्भवति सः भवति विषयः। तथा च स्थूल पृथिवी अनुभवं सम्पाद्य सुखं वा दुःखं वा जनयति। यथा आम्रफलं पार्थिवम्। आम्रफलं ज्ञायते, मैंगो, तत् किमस्ति? पार्थिवमस्ति, पृथिवी सम्बद्धमेव अस्ति खलु। तस्य खादनेन किं भवति? सुखं जायते, तत् सम्यक् मधुरं भवति फलम्। अथवा यदा भूक्षा भवति तदा सुखं बहु अनुभूयते। कण्टकमस्ति, तदपि पार्थिवं, किन्तु कण्टकवेधने तु दुःखम् उत्पद्यते। इत्यतः किं जातं? कण्टकं तत्र दुःखस्य साधनं जातम्, आम्रफलं सुखस्य साधनं जातम्। एवम् अनुभवद्वारा सुखदुःखयोः कारणीभूताः पार्थिवाः पदार्थाः विषयाः भवन्ति। अतः शरीरम् इन्द्रियञ्च विना अन्यत् सर्वं विषये अन्तर्भवति। यद्यत् पार्थिवं भवति प्रायः इन्द्रियातिरिक्तं शरीरातिरिक्तं, नाम अस्मत् शरीरातिरिक्तं घ्राणेन्द्रिय ध्वनिः न श्रूयते महोदय। मध्ये त्रुटितं वा?
आम् कियत्पर्यन्तं श्रुतं? पार्थिवं तत्पर्यन्तमेव हा यद् सुखदुःखस्य कारणं सुखदुःखसाधनं भवति तद्भवति सः भवति विषयः। तथा च सुख यथा आम्रफलं कण्टकम् उभयमपि आम्रफलमपि पार्थिवमेव कण्टकमपि पार्थिवमेव, किन्तु आम्रफलस्य भक्षणे सुखं भवति, कण्टकस्य वेदने सति दुःखं भवति। अतः सुखदुःखयोः साधनं किं जातं तत्र विषयः आम्रफलम् अथवा कण्टकम् इति सुखदुःखसाधनस्य विषयत्वेन परिगणनं क्रियते इत्यतः एवं रूपेण पुनः पृथिवी त्रिविधा इति निरूपणं सञ्जातम्। अनेन पृथिव्याः निरूपणं समाप्यते। कण्टकम् इत्युक्ते किं तत् काटा। काटा काण्टा अवगतं वा? आम् महोदय। आं महोदय। तर्हि पुनः तर्हि अनेन अयं पाठः समाप्यते।